अमूल्यधन्यानि दिनान्तराणि हरे त्वदालोकनमन्तरेण अनाथबन्धो करुणैकसिन्धो हा हन्त कथं नयामि किमिव शृणुमः कस्य भ्रूमः कथं कृतमाशया कथयत कथां धन्या मन्यामहो हृदयेशयः मधुरमधुरस्मेराकारे मनोनयनोत्सवे कृपणा कृष्णे तृष्णाचिरं बतलम्बते आभ्यां विलोचनाभ्याम् अम्बुजदलललितलोचनं बालम् द्वाभ्यामपि परिरब्धुं दूरे मम हन्तदैवसामग्री अश्रान्तस्मितमरुणारुणधरोष्टं हर्षाद्रद्विगुणमनोज्ञवेणुगीतं विभ्राम्यद्विपुलविलोचनार्तमुग्धं वीक्षिष्ये तव वदनाम्बुजं कदा नो लीलायताभ्यां रसशीतलाभ्यां नीलारुणाभ्यां नयनाम्बुजाभ्याम् आलोकयेदद्भुतविभ्रमाभ्यां बालः कदा कारुणिकः किशोरः।